వెనకాల తీసుకో. कामान् कामकामाय मह्यं वैराज वैश्रवणाय स्वस्ति राज्यं भोज्यं राज्यं वैराज्यं राज्यं राज्यमाधिपत्यमयम् महागणेश प्रभु धर्मस्य विजयोस्तु धर्मस्य नाशोस्तु नानिशो सद्भावनास्तु विश्वस्य कल्याणमस्तु संरक्षणमस्तु लोकाः समस्ताः सुखिनो सनातन धर्म की जय। श्री विघ्नराजं भजे भजे संततमहं कुन्दरमुखं शङ्करसुतं तमिह श्रीविघ्नराजं भजे संततमहं तन्तिकुन्दरमुखं अन्तकान्तकसुतं तमिह श्रीविघ्नराजं भजे कनककेयूरभारावळी कलितगम्भीरगौरगिरि शोभं सुशोभं कामादिभयभरितमूढमदकलिकलुषखण्डितमखण्ड प्रतापम् सनकशुकनारद पतञ्जलि पराशरमतङ्गमुनिसङ्ग सलापो सत्यपरमज्जनयन प्रमुद मुक्तिकरः त्वमसि नित्यनिगमादिस्वरूपं श्रीविघ्नराजं भजे श्रीविघ्नराजं भजे श्रीविघ्नराजं भजे भजे नायकं विनाशिते भदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकं न चेतरातिभीकरं न कोटितार्कभास्वरं नमत्सुरारिनिर्झरं नतादिकापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं दैत्यकुञ्जरं धरेतरोदरं परं वरेणवक्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनातिभाजनं चिरन्तनो विभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणं निशान्तकान्तदन्तकान्तहन्तकान्तकात्मजम् अचिन्त्यहीनमन्तहीनमन्तराय कुन्दनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि महागणेश पञ्चरत्नमादरेण